सूच मे प्रसूच मे शीरं च मे लयश्च मे ऋतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वं च मे न मित्रं च मे भयं च मे सुखं च मे शयनं च मे सूषा च मे सुदिनं च मे ऊर्च मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रं च मे औद्भिद्यं च मे रयिश्च मे रायुश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षितिश्च मे कूयमाश्च मे अन्नं च मे क्षुश्च मे बृहयश्च मे यवाश्च मे माषाश्च मे तिलाश्च मे मुद्गाश्च मे खल्वाश्च मे गोधूमाश्च मे मुसुराश्च मे प्रियङ्गवश्च मेणवश्च मे श्यामाका मे दीवाराश्च मे अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे शिखताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे शीसं च मे त्रपुश्च मे श्यामं च मे लोहं च मे अग्निश्च मे आपश्च मे विरुधश्च मे ओषधयश्च मे कृष्णपच्यं च मे कृष्णपच्यं च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्तां वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च मे एवश्च मे इतिश्च मे गतिश्च मे अग्निश्च मे इन्द्रश्च मे सोमश्च मे इन्द्रश्च मे सविता च मे इन्द्रश्च मे सरस्वती च मे इन्द्रश्च मे पूषा च मे इन्द्रश्च मे बृहस्पतिश्च मे इन्द्रश्च मे मित्रश्च मे इन्द्रश्च मे वरुणश्च मे इन्द्रश्च मे त्वष्टा च मे इन्द्रश्च मे धाता च मे इन्द्रश्च मे विष्णुश्च मे इन्द्रश्च मे श्विनौ च मे इन्द्रश्च मे मरुतश्च मे इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च मे इन्द्रश्च मे अन्तरिक्षं च मे इन्द्रश्च मे ज्यौश्च मे इन्द्रश्च मे दिशश्च मे इन्द्रश्च मे मूर्धा च मे इन्द्रश्च मे प्रजापतिश्च मे इन्द्रश्च मे आगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मेऽधिपतिश्च मे उपागुंसुश्च मे अन्तर्यामश्च मे ऐन्द्रमायवश्च मे मैत्रावरुणश्च मे आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे आग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च मे ऋतुग्रहाश्च मे तिग्राह्याश्च मे ऐन्द्राग्नश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे यद्भश्च मे बर्हिश्च मे वेदिश्च मे धिष्णियाश्च मे सृजश्च मे चमसाश्च मे क्रावाणश्च मे स्वरवश्च मे उपरवाश्च मे धिषमणे च मे द्रोणकरसश्च मे वायुव्यानि च मे पूतभृच्च मे आधवनीयश्च मे आग्नेयध्रं च मे खविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे वपृथश्च मे सुगाकारश्च मे अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे यौश्च मे शक्वरीरङ्कुलज्योतिषश्च मे यज्ञेन कल्पन्तामृच्च मे साम च मे स्तोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतुश्च मे व्रतं च मे होरात्रयोर्वृष्ट्याबृहद्रतन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवा च मे तुर्यौही च मे पष्ठवाच मे पष्ठौही च मे उक्षा च मे वशा च मे ऋषभश्च मे वेहच्च मे नड्वां च मे धेनुश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां व्यानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे अष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च बीजश्च क्रतुश्च सुवश्च मूर्धा च विस्नियश्चाञ्च जनश्चाञ्चश्च भौवनश्च भुवनश्चाधिपतिश्च इडादेवहोर्मनुर्यज्ञनेर्बृहस्पतिरुग्धा मदानिशकंसि सद्विश्वे देवासूक्तमा च पृथिवीमातर्मामाहिगुंसेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ओम शांति शांति शांतिः यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनातिरिक्तं यत्किञ्चिदाभिर्गीर्भिरुदीरयेतु. Now chamakam is also over.
take out the Shivalingam from the plate, collect all the Abhisheka material into a vessel. Once again keep the lingam in the center of the plate for Suddhodaka Snana Upacharam. Now perform Abhishekam with the water in your tumbler. Apohishtama yopamaha tana vurjeta dhatana maherana yachakshashe yova sivata morasaha tasya bhajaya tehanaha ushatiriva mataraha tasma arangamamavaha yasyakshaya yajinvadha apo janayadhachanaha iti Uma Maheshwara Swamine snanam samarpayami. Now take out the lingam and clean it with a good nice cloth. Apply gandham and kunkumam to it. Place it on the platform in its original place. Jyeshtaya namaha iti Sri Uma Maheshwara Swamine vastram samarpayami. Offer some flowers or akshata at the feet of the deity. Sreshtaya namaha iti Sri Uma Maheshwara Swamine upavitam samarpayami. Offer some flowers or akshata at the feet of the deity. Rudraya namaha iti Sri Uma Maheshwara Swamine abharanani samarpayami. Offer some flowers or akshata at the feet of the deity. Kalaya namaha iti Sri Uma Maheshwara Swamine Sri Gandhan dharayami. Gandhasyopari alankaranartham haridra kunkumam samarpayami. Already gandham and kunkum is applied, isn't it? So offer akshata now. Kalavikarnaya namaha iti Sri Uma Maheshwara Swamine namaha akshatam samarpayami. Offer some akshata at the feet of the deity. Balavikarnaya namaha iti Sri Uma Maheshwara Swamine namaha pushpam samarpayami. Offer some flowers at the feet of the deity. Now Archana, that is worshipping with flowers or akshata. I will be chanting Shiva Ashtotra Shatanamavali. Listen every name with attention and offer flowers or akshata when Namaha is chanted. Also please note, there is Shiva Sahasranamavali cassette rendered by me for this Sangeeta company. If you have that cassette and if you have time and desire to perform Sahasranama Archana, now you can perform it. You can bypass the following Namavali recited here in this cassette and start Sahasranamavali cassette. After Sahasranamavali, you have to play Gauri Ashtotra Shatanamavali from this cassette and continue. Start Archana. Om Shivaya namaha, Om Maheshwaraya namaha, Om Shambhave namaha, Om Pinakine namaha, Om Shashishekharaya namaha, Om Vamadevaya namaha, Om Virupakshaya namaha, Om Kapardine namaha, Om Neelalohitaya namaha, Om Shankaraya namaha, Om Solapanaye namaha, Om Khatwangine namaha, Om Vishnuvallabhaya namaha, Om Sipivishtaya namaha, Om Ambikanathaya namaha, Om Srikanthaya namaha, Om Bhaktavatsalaaya namaha, Om Bhavaya namaha, Om Sharvaya namaha, Om Trilokeshaya namaha, Om Shitikanthaya namaha, Om Shivapriyaya namaha, Om Ugraya namaha, Om Kapaline namaha, Om Kamaraye namaha, Om Andhakasurasodaraya namaha, Om Gangadharaya namaha, Om Lalatakshaya namaha, Om Kalakalaya namaha, Om Kripanidhaye namaha, Om Bhimaya namaha, Om Parashuhastaya namaha, Om Mrugapanaye namaha, Om Jatatharaja namaha, Om Kailasamasine namaha, Om Kavachine namaha, Om Kathoraya namaha, Om Tripurantakaya namaha, Om Rushankaya namaha, Om Rushabharudhaya namaha, Om Bhasmodhulita Vigrahaya namaha, Om Samapriyaya namaha, Om Swaramaya namaha, Om Trayimurtaye namaha, Om Anishwaraya namaha, Om Sarvajnaya namaha, Om Paramatmane namaha, Om Somasuryagnilochanaya namaha, Om Havishe namaha, Om Yajnamayaya namaha, Om Somaya namaha, Om Panchavaktraya namaha, Om Sadashivaya namaha, Om Vishveshwaraya namaha, Om Veerabhadraya namaha, Om Gananathaya namaha, Om Prajapataye namaha, Om Hiranyaretase namaha, Om Durdharshaya namaha, Om Girishaya namaha, Om Girishaya namaha, Om Anaghaya namaha, Om Bhujangabhushanaya namaha, Om Bhargaya namaha, Om Giridhanvan